वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां स्वागतमस्ति। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बगोलायां व्याकरण विभागे सहायक आचार्य रूपेण नियुक्तोऽस्मि। अद्य भवतां कृते निपातार्थ निरूपणाख्ये पाठे शाब्दिकमतं तार्किकमतं च अधिकृत्य अध्यापयिष्यामि। अयं पाठः निपातार्थ प्रकरणे प्रथमः भवति। अत्र मुख्यांशाः भवन्ति शाब्दिकमतं निपातानां द्योतकत्वे, तत्र द्योतकत्वस्वरूपं, ततः तार्किकमतं, तार्किकमतखण्डनं, भूषणकार मतानुवादः, तत्खण्डनं च, एवमेव निपातानां सार्थकत्व प्रतिपादनम् इति। इत्येते अंशाः भवतां पुरतः अस्मिन् पाठे प्रतिपाद्यन्ते। इतः प्राक्तन पाठे भवद्भिः धात्वर्थ विषये मतमतान्तर अनुशीलन पुरस्सरं शाब्दिकानाम् एतद्विषये यः परमसिद्धान्तः फलव्यापारौ धात्वर्थः तिङर्थः कर्तृकर्म संख्याकालाः शाब्दबोधश्च व्यापार मुख्य विशेषकः इति अधीतमासीत्। अस्मात् पाठादारभ्य निपातानां द्योतकत्वम् उत वाचकत्वम् इति विषयमधिकृत्य विचारः प्रवर्तिष्यते। तत्र धात्वर्थ विषये यथा शाब्दिकैः सह नैयायिकादीनां महानासीत् मदभेदः, तथैव निपातानां द्योतकत्वं वाचकत्वं वा अस्मिन्नपि विषये नैयायिकानां शाब्दिकानां च अस्ति महान् मतभेदः। एवञ्च प्रकरणे अस्मिन् निपातानां द्योतकत्वं वाचकत्वं वा इति सयुक्तिकत्वं प्रतिपादयिष्यते। तत्र धात्वर्थ विषये यथा शाब्दिकैः सह नैयायिकादीनां महानासीत् मतभेदः, तथैव निपातानां द्योतकत्वं वाचकत्वं वा अस्मिन्नपि विषये नैयायिकानां शाब्दिकानां च अस्ति महान् मतभेदः। एवञ्च प्रकरणे अस्मिन् निपातानां द्योतकत्वं उत वाचकत्वम् इति सयुक्तिकं प्रतिपादयिष्यते शाब्दिकमतानुसारेण। मध्ये च इवादिनिपातानां नयर्थस्य च विचारः विशिष्य करिष्यते अग्रिमपाठे। अस्मिन् पाठे ये अंशाः विचारणीयाः ते सूचिताः एव। ततः प्राक् अस्माभिः इदं ज्ञातव्यं संक्षेपेण यत् निपातानां द्योतकत्वं वाचकत्वम् इत्यधिकृत्य भिन्न भिन्न शास्त्रकाराणां मतं किम् इति। तत्र आदौ शाब्दिकाः धातूनामेव वाचकत्वं, निपातास्तु तत्तदर्थस्य द्योतकाः। उपसर्गाणां येन हेतुना द्योतकत्वं तेनैव हेतुना तदतिरिक्त निपातानामपि द्योतकत्वमेव इति दीक्षितादयः वैयाकरणाः वदन्ति। निपातानां च केषाञ्चित् वाचकत्वमपि वर्तते इति भर्तृहरि मतानुसारेण नागेशेन कथ्यते। ततः धातोः अतिरिक्ततया यः अधिकार्थः प्रतीयते सः निपातानामिति स्वीकृत्य तद्विपरीततया नैयायिकाः उपसर्गाणां द्योतकत्वं तदतिरिक्त निपातानां वाचकत्वम् इति अभिप्रयन्ति। अन्ये केचित् शास्त्रकाराः उपसर्गाणां निपातानां च वाचकत्वमेवेति पक्षान्तरमपि स्वीकुर्वन्ति। एवञ्च पक्षत्रये स्थिते कतमः पक्षः ज्यायानिति विचारः अत्र क्रियते। अत्र ये विषयाः मुख्यतया प्रतिपादनीयाः, निपातानां द्योतकत्व वाचकत्व विषये शाब्दिकमतं, तत्र नैयायिकमतं, तत्खण्डनं, निपातानां केषाञ्चित् वाचकत्वमपि इति निरूपणं, कस्मिंश्चित् प्रसंगे भूषणकार मतानुवादः तत्खण्डनम् इति सर्वं वर्तते। तत्क्रमेण उपस्थापयिष्यामि। तत्र ग्रंथकारः तार्किकमत खण्डनात् प्राक् स्वमतं प्रस्तौति।
अनुभूयते सुखं साक्षात्क्रियते गुरुः इत्यादौ निपातानां द्योतकत्वेन अनुभव साक्षात्कार रूप फलयोः धात्वर्थत्वेन सकर्मकत्वं कर्मसंज्ञकार्थान्वयर्थकत्वं सकर्मकत्वमिति निष्कृष्टमतेपि फलाश्रयतया कर्मसंज्ञकस्य धात्वर्थफले एव अन्वय औचित्येन द्योतकत्वम् आवश्यकम् इति मूलपङ्क्तिः वर्तते। अस्याः विवरणं क्रियते। नैयायिकाः उपसर्गाणां द्योतकत्वं निपातानां च वाचकत्वम् इति वैषम्यं प्रकटयन्ति। अत्र निपाताः इत्युक्ते चादयो सत्त्वे इति सूत्रोक्ताः अद्रव्यार्थाः चादयः, प्रादयः इति सूत्रोक्ताः अद्रव्यार्थाः प्रादयश्च गृह्यन्ते। क्रियायोगे तु येषां प्रादीनाम् उपसर्गसंज्ञा विहिता। तत्र यथा शाब्दिकाः उपसर्गाणां द्योतकत्वम् अभिप्रयन्ति तथैव नैयायिका अपि। परन्तु निपात विषये ते धातोः अतिरिक्ततया अत्र अधिकार्थस्य प्रतीतेः सोऽर्थः निपातानाम् इति वाचकत्वं हि तेषाम् इति साधयितुं प्रयतन्ते। तन्निराकर्तुम् इदमारब्धम् अत्र ग्रन्थकारेण यदि निपातानां द्योतकत्वं न स्यात् तर्हि अनुभूयते सुखं साक्षात् क्रियते गुरुः इत्यादौ धातोः सकर्मकत्वमादाय कर्मणि लकारः नोपपद्येत। अस्मिन् विषये पक्षत्रयस्य उपस्थापनम् एवं कर्तुं शक्यते। अनुभूयते सुखं साक्षात् क्रियते गुरुः इत्यादौ प्रतीयमान अनुभव साक्षात्काराद्यर्थ निरूपिता शक्तिः धातोः उपसर्गस्य उपसर्ग विशिष्ट धातोः वा इति पक्षत्रयम्। तत्र प्रथमपक्षे यदि धातोः सा शक्तिः स्वीक्रियते तथा सति उपसर्गरहिते भवति इत्यादावपि अनुभवादिरूपार्थस्य प्रतीतिः स्यात्, सा च न भवति। द्वितीयस्यापि न तथा। अनुभवरूपार्थस्य उपसर्गार्थत्वे तु तस्याः अप्रकृत्यर्थतया तत्र आख्यातार्थस्य अन्वयः न स्यात्। प्रत्ययानां प्रकृत्यर्थान्वित स्वार्थबोधकत्व व्युत्पत्तेः। प्रत्यया हि प्रकृत्यर्थेन अन्वितं स्वार्थं बोधयन्ति इति तदर्थः। एवमेव अनुगच्छति इत्यादावपि अनुभवादिरूपार्थस्य प्रतीतिश्च स्यादित्यपि दोषः अस्मिन् पक्षे वर्तते। एवञ्च यः अनुः तत्र अनुभवति इत्यत्र आसीत्, अनुगच्छति इत्यत्रापि सैव अनुः इति कृत्वा अनुभवरूपार्थः यदि अनु इति उपसर्गस्य स्यात् अथवा अनु इति निपातस्य स्यात् तर्हि अनुगच्छति इत्यादावपि तस्य प्रतीतिः भवेत् इति दोषः वर्तते। विशिष्टार्थस्य सा अनुभवादि रूपार्थाशक्तिः इति स्वीक्रियते चेत् विशिष्टानुपूर्व्याः शक्ततावच्छेदकत्वे विनिगमनाविरहात् अव्यवहितोत्तरत्वसम्बन्धेन अनुविशिष्टभूशब्दस्य अव्यवहितपूर्वत्वसम्बन्धेन भूशब्द विशिष्टस्य अनोः वा वाचकत्वकल्पने गौरवं भवति। यत् अनुविशिष्टस्य भूशब्दस्य उत भूविशिष्ट अनु इत्यस्य इत्यत्र कस्यचित् एकस्य वाचकत्वे दृढतरयुक्त्यभावः इत्यर्थः अस्य वादस्य। किंच विशिष्टस्य प्रकृतित्वाभावेन तदर्थे प्रत्ययार्थ अन्वय अनापत्ति रूप दोषोपि भवति। तेन अनुभवाद्यर्थः धातोरेव उपसर्गस्तु तस्य द्योतक एव इति निष्कर्षः अत्र वक्तव्यः। अतएव अनुभव साक्षात्कार रूप फलवाचकत्वेन कर्मणि लडादि व्यवस्था सिद्ध्यति इति ग्रन्थकारस्य आशयः वर्तते। एवञ्च पूर्वोक्तरीत्या निपातानां द्योतकत्व सिद्धे किं नाम द्योतकत्वमिति जिज्ञासायां तल्लक्षणम् एवं अवतारयति ग्रन्थकारः। द्योतकत्वञ्च स्वसमभिव्याहृत पदनिष्ठ वृत्त्युद्बोधकत्वमिति। अत्र स्वं नाम द्योतकत्वेन अभिमतम् उपसर्गादिपदं तत्समभिव्याहृतं नाम तेन सहोच्चारितं धातुपदं तन्निष्ठा या वृत्तिः नाम अनुभव साक्षात्काराद्यर्थ निरूपिता या वृत्तिः तस्याः
उद्बोधकत्वं निपातानाम् इति कृत्वा अत्र लक्षणसमन्वयः। क्वचित्तु क्रियाविशेष आक्षेपकत्वं द्योतकत्वम् इति स्वीक्रियते। यथा प्रादेशं विलिखति इत्यादौ वि इति मानक्रियाक्षेपकः, प्रादेशं विमाय नाम परिच्छिद्य लिखति इत्यर्थः। अत्र प्रादेशस्य लेखनकर्मत्वासंभवेन कर्मकारकविभक्तेः लिखति इत्यनेन योगाभावात् वि इत्यनेन मानक्रिया आक्षिप्यते, तेन विलिखति इत्यस्य पूर्वोक्तः विमाय लिखति इत्यर्थः उपपद्यते। प्रादेशस्य च कर्मत्वेन आक्षिप्तक्रियायाम् अन्वयः। एतादृशस्य क्रियाविशेष आक्षेपकत्वरूपद्योतकत्वस्वीकारे प्रमाणमपि अस्ति। तत्र भाष्यप्रदीपे अथशब्दानुशासनम् इत्यत्र अथशब्दस्य क्रियाक्षेपकत्वं कैयटेन उक्तम्। एतदेव तत्र प्रमाणम्। यदि क्रियाक्षेपकत्वरूपद्योतकत्वं न स्यात् तर्हि कैयटोक्तस्य असङ्गतिरेव। तत्र हि प्रदीपे अनेक क्रिया विषयस्यापि शब्दानुशासनस्य प्रारभ्यमानता अथशब्द सन्निधानेन प्रतीयते इति कैयटः कथयति। तत्र उद्योतकारः एतावतैव द्योतकत्वम् इति भावः इत्यादि तत्र कथयति। विलिखति अथशब्दानुशासनम् इत्यादिषु स्वसमभिव्याहृतत्वादिरूपद्योतकत्वस्य अभावात् क्रियाक्षेपकत्वरूपद्योतकत्वस्य स्वीकारः। तस्मादेव क्वचित् क्रियाक्षेपकत्वरूपद्योतकत्वमपि स्वीक्रियते इत्युक्तं ग्रन्थकारेण। क्वचित्तु पूर्वोक्त उभयरूपद्योतकत्वस्य असंभवात् सम्बन्धपरिच्छेदकत्वं हि द्योतकत्वम् इति स्वीक्रियते। यथा कर्मप्रवचनीयानाम्, इदं हि कर्मप्रवचनीयाः इति भाष्यानुरोधेन स्वीक्रियते। तत्र हि भाष्ये कर्म नाम क्रिया, एवञ्च कर्म क्रियां कर्मशब्दः अत्र क्रियापरः, तस्मात् कर्म क्रियां प्रोक्तवन्तः इति कर्मप्रवचनीयाः। के पुनस्तथा ये सम्प्रति क्रियान्नाहुः, ये अप्रयुज्यमानस्य क्रियामाहुः ते कर्मप्रवचनीयाः इति अन्वर्थसंज्ञात्वम् उक्तम्। एवञ्च कर्म नाम क्रियां प्रोक्तवन्तः ते कर्मप्रवचनीयाः इति अन्वर्थसंज्ञात्वम् उक्त्वा सम्बन्धपरिच्छेदकत्वं हि द्योतकत्वम् इति स्वीक्रियते। अस्य मूलं तावत् वाक्यपदीयेपि लभ्यते। तत्र उक्तं वाक्यपदीये क्रियाया द्योतको नायं सम्बन्धस्य न वाचकः नापि क्रियापदाक्षेपि सम्बन्धस्य तु भेदकः इति। अनेन भाष्ये क्रियामाहुः इत्यत्र क्रियापदं क्रियासम्बन्धपरमिति ज्ञायते। विशिष्टस्य नवाचकत्वम् इति तृतीयकल्पे इदमपि ज्ञातव्यं यत् उपसर्गसहितस्य धातुत्वे किं बाधकम् इति चेत् अनुभू इत्यादि विशिष्टस्य धातुपाठे अपाठात् न धातुत्वं, यतो हि धातुपाठे भूसत्तायाम् इत्यादि रीत्या एव पाठः लभ्यते, न तु तत्र अनुभू इत्यस्य अनुभवरूपार्थे तथा पाठः कृतः पाणिनिना। किञ्च विशिष्टस्य धातुत्वे अडाद्यव्यवस्था च स्यात्। अस्य अयं भावः यदि विशिष्टस्य धातुत्वम् अङ्गीक्रियेत तदा तस्यैव अंगसंज्ञायां लुङ् लङ् लङ्क्षु अडुदात्तः इति सूत्रेण उपसर्गात् प्रागेव अडागमः स्यात्। एवमेव हलादि धातूनाम् अप अनु उप इत्याद्यजाद्युपसर्गयोगे विशिष्टस्य धातुत्वात् अजादित्वापत्तिः, तेन तत्रापि आडजादीनाम् इत्यनेन आडागमश्च स्यात् क्वचित् इति अयमपरः दोषः। अपि च लिटिधातोरनभ्यासस्य इत्यनेन विधीयमानं द्वित्वमपि विशिष्टस्य प्रथमेकाजभागस्य भवेत्, तेन च आपद्येत महदनिष्टं। तेन केवलस्यैव धातुत्वं निपातोपसर्गाणां तु द्योतकत्वमेव इति सिद्धम्। एवञ्च अनया रीत्या
यः तृतीयः कल्पः आसीत् तत्र विशिष्टस्य कुतो न वाचकत्वं स्वीक्रियते। विशिष्टस्य वाचकत्वम् इत्युक्ते अनुभवादिरूपः यः अर्थः लभ्यते स विशिष्टस्य इति कुतो न स्वीक्रियते, तत्र इदम् अपि प्रमाणम्। एतावता निपातानाम् उपसर्गाणां च द्योतकत्वं भवति इति निरूप्य शाब्दिकमते द्योतकत्वं कथमिति निरूपितं। सम्प्रति निपातानां वाचकत्वनिर्णये तार्किकाः किं कथयन्ति इति तार्किकमतस्य उपन्यासः क्रियते। तार्किकास्तु उपसर्गाणां द्योतकत्वं तदितरनिपातानां वाचकत्वम् इति वदन्ति। तत्र कोशप्रमाणं च प्रदर्शयन्ति साक्षात् प्रत्यक्षतुल्ययोः इति। एवमेव नमः पदेन देवाय नमः इत्यादौ नमस्कारार्थस्य दानावसरे गवे नमः इत्यत्र पूजार्थस्य प्रसिद्धत्वम् इत्यादिकं कथयन्ति। कः अभिप्रायः अस्य एवं कथनस्य इत्युक्ते प्रत्यक्षतुल्ययोः इत्यत्र सप्तम्याः वाचकत्वेन प्रत्यक्षतुल्ययोः वाचकः साक्षात् शब्दः इति कोशात् गम्यते इति तेषाम् अभिप्रायः। अतएव कोशे वाचकानामेव पाठः इत्युक्तिरपि संगच्छते इति कथयन्ति ते। निपातानां वाचकत्वादेव नमः पदस्य अर्थभेदः भवति। एकत्र देवाय नमः इत्यत्र नमस्कारार्थरूपः लभ्यते, गवे नमः इत्यादौ तु पूजार्थश्च लभ्यते इति। अत्र एवमुक्ते नैयायिकं प्रति प्रश्नः क्रियते अस्माभिः। साक्षात् क्रियते गुरुः इत्यादौ कर्मणि लकारो न स्यात्, तथा हि केवल क्रयधातोः सकर्मकत्वेपि साक्षात्कारार्थे सकर्मकत्वाभावः स्वार्थ फल व्यधिकरण व्यापार वाचकत्वरूप सकर्मकत्व लक्षणस्य तत्र असत्वात्। यतः साक्षात्कारादिफलं निपातवाच्यं न तु धातुवाच्यं। सकर्मकत्वं च तत्रैव यत्र फलं धातुवाच्यं स्यात्। एवंच निपातवाच्यस्य साक्षात्कार रूप फलस्य आश्रयत्वं गुरोः न संभवति इत्यतः तत्र कर्मणि लकारो न स्यात्, गुरोः कर्मत्वं न स्यात् इति आक्षेपः अस्माकं नैयायिकानां कृते। तत्र नैयायिकस्य इदम् उत्तरं। नैयायिकाः एवं कथयन्ति, अस्माकं मते निपातानां वाचकत्वेपि साक्षात् क्रियते गुरुः इत्यादौ कर्मणि लकारः उपपद्यते एव। यतः अस्मन्मते सकर्मकत्वं नाम स्वसमभिव्याहृत निपातान्यतरार्थ फल व्यधिकरण व्यापारवाचकत्वम् इति। ते नैयायिकाः किं कुर्वन्ति इत्युक्ते सकर्मकत्व लक्षणस्यैव परिष्कृत्य अन्यथा वदन्ति। तदेव उक्तं स्वसमभिव्याहृत निपातान्यतरार्थ फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वमिति। अत्र स्वं नाम धातुः, स्वसमभिव्याहृत इत्युक्ते धातु समभिव्याहृत निपातः, तदन्यतरस्य अर्थः यत् फलं तादृश फल व्यधिकरण व्यापारवाचकत्वं सकर्मकत्वम्। एवंच प्रकृते साक्षात्कार रूपार्थस्य निपात वाच्यत्वेपि न धातोः सकर्मकत्व हानिः न वा कर्मणि लकार अनुपपत्तिः इति। अनया रीत्या तैः नैयायिकैः तत्र गुरोः नाम कर्मत्वं सिद्ध्यति, तत्र सकर्मकत्वं च धातोः कथम् इति लकारोऽपि तत्र उपपद्यते इति प्रतिपादितम्। एवं सकर्मकत्वं यदुक्तं तैः तत्र कर्मणि लकारोऽपि साधितः। तत्र अस्माभिः पुनः एवं प्रश्नः क्रियते, एवमपि कर्मत्वं नाम अस्मन्मते नाम शाब्दिकानां मते धात्वर्थ फलाश्रयत्वम् इत्येव। तादृश धात्वर्थ फलाश्रयत्व रूप कर्मत्वस्य अत्र असत्वात् कथं गुरोः कर्मत्वम् इति। यतः अत्र यत् फलं वर्तते साक्षात्कार रूपार्थं फलं तन्निपातवाच्यं भवति, न तु तद्धातुवाच्यं। तस्मात् धात्वर्थ फलाश्रयत्वम् इति कर्मत्वम् अस्मन्मते, तस्मात् गुरोः कर्मत्वं कथं वा साधयन्ति भवन्तः इति प्रश्नः। अस्माभिः एवं पृष्टे
तेषाम् उत्तरम् एवं भवति कर्मत्वं च अत्र सकर्मकत्ववदेव स्वीक्रियताम्। नाम स्वसमभिव्याहृत निपातान्यतरार्थफलशालित्वं कर्मत्वम् इति कर्मत्वस्य लक्षणम् अस्माभिः उच्यते। अत्रापि स्वं नाम धातुः, धातु समभिव्याहृतं नाम निपातः, तदन्यतरवाच्यं यत् फलं तच्छालित्वं गुरोः इति तादृशफलशालित्वात् उपपद्यते एव गुरोः कर्मत्वं। तस्मात् गुरोः कर्मत्वमपि उपपन्नम्, एवमेव तत्र कर्मणि लकारश्च सिद्ध्यति, नास्ति कापि विप्रतिपत्तिः इति नैयायिकानाम् उत्तरम्। एतावता नैयायिकैः यया रीत्या सकर्मकत्वम् अनन्तरं कर्मत्वं नाम किम् इति परिष्कृत्य यदुक्तं तत्सर्वम् अयुक्तं भवति इति शाब्दिकैः पुनः तेषां मतखण्डनं क्रियते। एवञ्च पूर्वोक्तरीत्या तार्किकैः यथा निपातानां वाचकत्वं समर्थितं तत्समर्थनाय सकर्मकत्व कर्मत्वं च यथा परिष्कृत्य उक्तं तत्सर्वं न संभवति। यतः उपसर्गाणां द्योतकत्वं तदितर निपातानां वाचकत्वम् इति तैः यदुच्यते तत्र वैषम्ये बीजाभावात् तथा अस्माभिः स्वीकर्तुं नैव शक्यते। तत्र बीजं किम् इति आदौ द्रष्टव्यम्। तेषां सविधे एतादृश वैषम्य प्रतिपादनाय बीजं किमपि नास्ति। प्रादयो हि क्रियायोगे उपसर्गसंज्ञकाः भवन्ति इत्येतावदेव तयोः अन्तरं, न तु तत्र तावता द्योतकत्व वाचकत्व विषयेपि अन्तरं किञ्चित् सिद्ध्यति। एवं समान प्रकृतिकानां केषाञ्चित् अर्थद्योतकत्वम् इतरेषां तद्वाचकत्वम् इति न युक्त्या प्रतिपद्यते। तस्मात् उपसर्गाणां द्योतकत्वं तदितर निपातानां वाचकत्वम् इति अयुक्तमेव। किञ्च अनुभूयते इत्यनेन साक्षात् क्रियते इत्यस्य समत्वमेव वर्तते, तत्रापि नास्ति भेदः। यथा अनुभूयते इत्यत्र अनुभवरूपार्थः धातोरेव न तु अनु इत्यस्य, तथैव साक्षात्काररूपार्थोऽपि धातोरेव। निपातस्य वाचकत्वस्वीकारे तु कर्मणि लकारः न स्यादिति पूर्वमेव निरूपितम् इत्यतः उभयोः समत्वम् आयाति इति अभिप्रायः अत्र। अपि च नामार्थ धात्वर्थयोः भेदेन साक्षादन्वयाभावात् निपातार्थ धात्वर्थयोः अन्वयस्यैव असंभवः। प्रकृते साक्षात्कार रूप फलं निपातार्थः, व्यापारमात्रं क्रयधात्वर्थः। तथा च फलस्य अनुकूलत्व संबंधेन व्यापारे अन्वयेन साक्षात्कारानुकूलो व्यापारः इति बोधो न स्यात्। अत्र विभक्त्यर्थद्वारा तु अन्वयो भवत्येव, परन्तु साक्षात् न भवति। नामार्थधात्वर्थयोः साक्षात् भेदेन अन्वयः अव्युत्पन्नः इति व्युत्पत्तौ निपातेतरत्वेन संकोचेतु न मानम्। एवञ्च नामार्थधात्वर्थयोः साक्षात् भेदेन अन्वयः अव्युत्पन्नः इति व्युत्पत्त्या साक्षात्कार रूप निपातार्थस्य व्यापार रूप क्रयधात्वर्थे अनुकूलत्व रूप भेद संबंधेन अन्वयः न भवितुमर्हति इति अभिप्रायः अत्र वर्तते। यदा तु अन्वयः नास्ति तदा साक्षात्कारानुकूल व्यापारः इति बोधोऽपि नास्ति। यदि च तथा अन्वयः अभ्युपगम्येत तर्हि तण्डुलं पचति इतिवत् तण्डुलः पचति इति प्रयोगस्यापि कर्मत्वेन अन्वये प्रामाण्यता स्यात्। किञ्च स्वसमभिव्याहृत निपातान्यतरार्थफलशालित्वं कर्मत्वम् इति कर्मलक्षणकथनेन निपातार्थफलाश्रयत्वेपि धात्वर्थान्वयं विना कर्मत्वस्य अनुपपत्तिः। इत्युक्ते प्रयागात् काशीं गच्छति देवदत्ते उत्तरदेश संयोगानुकूल व्यापार प्रयोज्य विभाग रूप फलाश्रयत्वात् प्रयागस्यापि कर्मत्वं प्राप्नोति। तद्वारणाय व्यापार प्रयोज्य फलशालित्वं कर्मत्वम् इत्यत्र फले धात्वर्थ विशेषणं देयम्। अर्थात् कर्मत्वमत्र धात्वर्थ व्यापार प्रयोज्य धात्वर्थ फलाश्रयत्वम् इति। प्रकृते साक्षात्कार रूपार्थस्य निपातार्थतया धात्वर्थत्वाभावात्
कर्मत्वं नोपपद्यते अनेन साक्षात्कार रूपार्थः निपातवाच्यः इति समर्थनाय तार्किककृत कर्मत्व लक्षण परिष्कारः प्रत्युक्तः। अस्मन्मते निपातानां द्योतकत्वात् साक्षात्कारादि रूपार्थस्य धातुनैव प्रतिपाद्यत्वात् तदाश्रयस्य कर्मत्वं सूपपन्नम् इति कृत्वा न कापि अनुपपत्तिः। तस्मात् निपातानामपि वाचकत्वमेव स्वीकार्यं यथा उपसर्गाणां निपातानामपि द्योतकत्वमेव स्वीकार्यं यथा उपसर्गाणां द्योतकत्वम् अस्माभिः अंगीक्रियते। सम्प्रति भूषणकार मतानुवादः क्रियते प्रसंगात्। एतावता तु आरंभे अस्माभिः किं कृतम् इत्युक्ते शाब्दिकमतं प्रतिपादितं, तत्र निपातानां द्योतकत्वम् इति प्रतिपाद्य तार्किकमतखण्डनं च कृतं। प्रकृते भूषणकार मतानुवादः क्रियते, तत्खण्डनं च क्रियते। कस्मिंश्चित् प्रसंगे इत्युक्ते निपातानां वाचकत्वं साधयितुं नैयायिकैः कश्चन प्रयासः कृतः। सः प्रयासः भूषणकारेण वैयाकरणभूषणे इति ग्रन्थे निराकृतः। तत्र भूषणकारेण यथा अयं प्रयासः निराकृतः तत्र कश्चन दोषः आयाति। यद्यपि भूषणकारस्य अभिप्रायः निपातानां द्योतकत्वम् इत्येव, परन्तु निपातानां वाचकत्व इति युक्तिं खण्डयितुं यया रीत्या प्रवृत्तिं प्रदर्शितवान् भूषणकारः, सा प्रवृत्तिः प्रकृते अनुपयुक्ता इति अत्र ग्रन्थकारस्य आशयः वर्तते। तदेव लिखति ग्रन्थकारः, यदपि केचित् शाब्दिकाः अत्र केचित् शब्देन भूषणकारस्यैव परामर्शः क्रियते, यतोहि अयमेव वादः तत्र उपलभ्यते। निपातानां वाचकत्वे शोभनः समुच्चयः इतिवत् शोभनश्च इत्यापत्तिः, घटस्य समुच्चयः इतिवत् घटस्य च इत्यापत्तिः, घटं पटञ्च पश्य इत्यादौ षष्ठ्यापत्तिश्च इत्याहुः इति तत्र भूषणकारस्य मतं यद्वर्तते तत्तथैव ग्रन्थकारेण अनूदितम्। अस्य कः अभिप्रायः इति किञ्चित् विविच्य ज्ञास्यामः। भूषणकारादयः शाब्दिकाः किं वदन्ति इत्युक्तौ निपातानां वाचकत्वम् इति नैयायिक मत निराकरणाय शोभनः समुच्चयः इतिवत् शोभनश्च, घटस्य समुच्चयः इतिवत् घटस्य च इत्यापत्तिं ते प्रदर्शयन्ति। तत्र हि समुच्चय शब्दस्य समुच्चयार्थवाचकत्वात् यथा शोभनरूपविशेषणान्वयः भवति तथैव निपातानां वाचकत्वे सति शब्दोपस्थाप्ये शोभनान्वयः आपद्येत। च शब्दोपस्थाप्यस्य विशेष्यतया भानं च स्यात् इत्यर्थः। एवमेव निपातानां वाचकत्वे नामार्थयोः विभिन्न विभक्तिकयोः भेदेन अन्वये घटपटयोः समुच्चयः इतिवत् घटस्य च पटस्य च इत्येव स्यात्, अन्यथा अन्वयः नोपपद्यते। घटं पटं च पश्य इत्यादौ घटस्य चकारेण सह अन्वयात् क्रियया सह अन्वयाभावेन घटपटात् षष्ठी विभक्तिः प्राप्नोति इति एवं रूपेण आपत्तयः अत्र भूषणकार मते सन्ति यदि निपातानां वाचकत्वं स्यादिति। अतः निपातानां द्योतकत्वं स्वीकार्यम् इति भूषणकारस्य आशयः। तत्र ग्रन्थकारस्य विप्रतिपत्तिः नास्ति, केवलं या रीतिः प्रदर्शिता तत्र कश्चन क्लेशः वर्तते। तस्माद् अधुना भूषणकारमतं खण्डयितुं प्रयतते ग्रन्थकारः। उपर्युक्तरीत्या यदुक्तं तद् न सम्भवति। कुतः इत्युक्ते शब्दशक्तिस्वभावेन निपातैः स्वार्थस्य परविशेषणत्वेनैव बोधनेन विशेषण अन्वय अप्रसंगः षष्ठ्याः अप्राप्तिश्च इत्यादि। यतः निपातशब्दैः प्रतीयमानः अर्थः सदैव विशेषणतया भासते शब्दशक्ति स्वभावात् तथा। अतः
चशब्दार्थे शोभन पदार्थस्य विशेषणतया अन्वयः नैव संभवति नापि घट पदार्थस्य अन्वयः चार्थेन भवति। इत्येतावता भूषणकारेण निपातानां वाचकत्वम् इति नैयायिकपद निराकरणाय यः प्रयासः कृतः, या रीतिः तत्र स्वीकृता, तत्र कश्चन क्लेशः वर्तते इति कृत्वा ग्रन्थकारः तन्मतखण्डनाय प्रवर्तते। शब्दशक्ति स्वभावेन निपातैः स्वार्थस्य परविशेषणत्वेनैव बोधनेन विशेषण अन्वयाप्रसंगः षष्ट्यप्राप्ति च इति इत्यादिकं तस्य अयं भावः निपात शब्दैः प्रतीयमानः अर्थः सदैव विशेषणतया एव भासते शब्दशक्ति स्वभावात्। अतः चशब्दार्थे शोभन पदार्थस्य विशेषणतया अन्वयः नैव संभवति नापि घट पदार्थस्य अन्वयः चार्थेन भवति। यदा सिद्धमेतत् निपातार्थः सर्वदा विशेषणतयैव भासते तर्हि तत्र विशेषणान्तरस्य अन्वय असंभवेन षष्ट्यपि न प्रवर्तते। अतः अनेन निपातार्थस्य विशेष्यतया भानं स्यात्, षष्ठ्यापत्तिश्च स्यात् इति भूषणकारोक्त आपत्तिद्वयमपि अयुक्तैव इति आयाति। किंच घटं पटञ्च पश्य इत्यादावपि घटस्य दृशिक्रियायामेव अन्वयः, तेनैव च तत्र द्वितीया च सिद्ध्यति। क्रियायाम् अन्वयाभावेन तु दृशिक्रिया निरूपित कर्मत्वाभावात् तत्र द्वितीया न स्यात्। अतएव घट समुच्चयवन्तं पटं पश्य इति बोधः तत्र भवति। ततः समुच्चयस्य प्रतियोग्याकांक्षायाः सन्निहितत्वात् घटः प्रतियोगी भवति। घटस्य समुच्चये प्रतियोगित्वेन अन्वयः अत्र पूर्वमेव कर्मत्व निरूपिका द्वितीयायाः सत्वात् षष्ठी न भवति। एवमेव पटे समुच्चयस्य अनुयोगिता निरूपकत्व संबंधेन अन्वयः भवति, न तु पटस्य समुच्चये अन्वयः। पटस्य समुच्चये अन्वये सत्यैव भेद निरूपिका षष्ठी च स्यात्। च शब्द द्योत्यस्य समुच्चयस्य असत्वभूतत्वात् तत्र लिंग संख्याद्यन्वयाभावात् षष्ट्याः अप्राप्तिरेव इत्यर्थः। अनेन सिद्धं भवति यत् पटस्य न विशेषणत्वं, षष्ठी तु विशेषणवाचकादेव। अतएव राज्ञः पुरुषः इत्यत्र राजपदोत्तर षष्ठी सिद्ध्यति। नामार्थयोः अभेदान्वय व्युत्पत्तिस्तु निपातातिरिक्त विषया। तेन नामार्थयोः अभेदान्वयस्तु भवति। यदा प्रातिपदिके लिंग संख्याद्यन्वयः भवत्येव, निपाते तु न तथा। अनेन निपातानां प्रातिपदिकत्वमेव न। अतएव नामार्थयोः अभेदान्वयः इति व्युत्पत्ति निपातातिरिक्त विषया इति स्वीकार्यम्। इत्येतावता ग्रंथकारेण भूषणकारस्य मते या काचित् अनुपपत्तिः आसीत् सापि निराकृता। अधुना द्योतकत्वेपि निपातानां सार्थकत्वं कथं, यतोहि अधुनैव अस्माभिः प्रतिपादितं निपातानां प्रातिपदिकत्वं न, तर्हि कथं तत् पुनः सार्थकत्वं प्रतिपाद्यते इत्युक्ते तदेव मनसि निधाय अधुना आरभते ग्रन्थकारः। द्योतकत्वेपि निपातानां सार्थकत्वं कथं भवति इति निरूप्यते। एवञ्च एतावता निपातानां द्योतकत्वं निरूपितमस्ति। तथा सति तेषां पृथगर्थाभावेन, यतः तेषां द्योतकत्वं तदा तेषां पृथगर्थाभावेन अर्थवत्वाभावात् प्रातिपदिकत्वं न स्यात्। तन्मनसि निधाय प्रश्नः एवं भवति, अत्र क्रियते। एवमुक्ते चादिनिपातानां द्योतकत्वेन अर्थवत्वाभावात् प्रातिपदिकत्व अनापत्या पदत्वाभावेन वा भवति वा गच्छति इत्यादि वाक्येषु तिङ् तिङः इति निघातः न स्यात्। यतः अत्र स्पष्टः प्रश्नः स्पष्टतया ज्ञातव्यः भवद्भिः।
चादिनिपातानां यदा द्योतकत्वं तदा पृथगर्थः नास्ति। एवञ्च अर्थवत्वाभावात् प्रातिपदिकत्वमपि नास्ति। यतः प्रातिपदिकत्वं नास्ति ततः पदत्वमपि नास्ति इति कृत्वा वा भवति वा गच्छति इत्यादि वाक्येषु तिङ् तिङ् इति निघातः न भवति। कथं तत् साधनीयम् इति प्रश्नस्य आशयः। अत्र उत्तरं निपातानाम् अर्थवत्वमपि द्योत्यार्थमादाय एव। शक्ति लक्षणा द्योतकता अन्यतम संबंधेन बोधकत्वस्यैव अर्थवत्वात् इति। अतएव अर्थवत्सूत्रे शक्ति लक्षणान्यतर रूप वृत्त्यर्थ बोधजनकत्व रूपार्थवत्वस्य तत्र निवेशः कृतः वर्तते। अन्यथा निपातेषु शक्ति लक्षणान्यतर वृत्त्यर्थ बोधजनकत्व रूप अर्थवत्वस्य असत्वात् तेषाम् अर्थवत्वं न स्यात्। अनेन द्योतकत्वेनापि अर्थवत्वं सिद्ध्यति न तु वाचकत्वेन इति आयातम्। अन्यथा तु यत्र वाचकत्वं तत्रैव अर्थवत्वम् इत्येव स्यात्, परन्तु द्योतकत्वेनापि अर्थवत्वं सिद्ध्यति इति अनेन प्रकट्येन प्रतिपादितम्। एतदर्थमेव व्यञ्जनावृत्तिस्वीकारश्च वर्तते। तदुक्तमासीत् अस्माभिः व्यञ्जनानिरूपणावसरे अत एव निपातानां द्योतकत्वं स्फोटस्य च व्यङ्ग्यता सिद्धा इति तत्र वाक्यपदीयकारस्य संगतिः इत्यादिकं सम्मतिः इत्यादिकं सर्वं तस्मिन् प्रकरणे अपि प्रतिपादितम्। एवमपि एतावता निपातानां द्योतकत्वेपि अर्थवत्वं नाम सार्थकत्वं वर्तते इति सार्थकता वर्तते इति निरूपितम्। एवं निरूपितेपि उत्तरपदार्थप्रधानः तत्पुरुषः इति लक्षणस्य नञ् समासविषये असङ्गतिः। कुतः इत्युक्ते नयः वाचकत्वे तस्यैव खलु प्राधान्यं भवति। अतः नञ् समासे उत्तरपदार्थस्य प्राधान्यं कथं वा स्यात् इति अधुना निरूप्यते। उत्तरपदार्थप्रधानः तत्पुरुष इति यत् उच्यते अस्माभिः तद् नञ् समासेपि सिद्ध्यत्येव। कुतः इत्युक्तौ नञ् समासे उत्तरपदार्थस्य प्राधान्यं द्योत्यार्थ अपेक्षयैव इति तत्र स्वीक्रियते चेत्। अत एव भूषणसारेपि उक्तं नञ् समासे चापस्य प्राधान्यात् सर्वनामता आरोपितत्वं नञ् द्योत्यं नह्यसोऽपि अति सर्ववत् इति। एवञ्च अब्राह्मणः इत्यादौ आरोपित ब्राह्मणत्व रूप द्योत्यार्थे प्रकारतायाः सत्वात् नयः सार्थकत्वेन ब्राह्मणस्य उत्तरपदत्वेन तत्प्राधान्य रूप तत्पुरुष सिद्धिः। तस्मात् नञ् समासेपि उत्तरपदार्थस्य प्राधान्यम् इति इदं लक्षणं संगतं भवति। इत्येतावता अस्मिन् पाठे ये मुख्यांशाः आसन् पूर्वमुक्ताः ते सर्वेपि निरूपिताः। क्रमेण अधुना भवतां कृते एतेषां सर्वेषामपि सारः उच्यते। यद्यद् भवद्भिः पाठे अधीतं तस्य सारः अधुना कथ्यते। तत्र पाठारम्भे संक्षेपेण उपसर्ग निपातानां द्योतकत्वम् उत वाचकत्वम् इति ज्ञातुं तद्विषयकं नैयायिकानां शाब्दिकानां च मतम् अतीव संक्षेपेण अस्माभिः प्रतिपादितमासीत्। तदित्थं शाब्दिकाः धातूनामेव वाचकत्वं, निपातास्तु तत्तदर्थस्य द्योतकाः उपसर्गाणां येन हेतुना द्योतकत्वं तेनैव हेतुना तद् अतिरिक्त निपातानामपि द्योतकत्वमेव इति दीक्षितादयः। केषाञ्चित् मते तु निपातानां वाचकत्वमपि वर्तते इत्यादिकं। धातोः अतिरिक्ततया यः अधिकार्थः प्रतीयते सः निपातानां भवति इति स्वीकृत्य तद्विपरीततया नैयायिकाः उपसर्गाणां द्योतकत्वं तदतिरिक्त निपातानां वाचकत्वम् इति अभिप्रयन्ति। अन्ये केचित् उपसर्गाणां निपातानां च वाचकत्वमेव इति पक्षान्तरमपि स्वीकुर्वन्ति इति संक्षेपेण तानि मतानि अस्माभिः दृष्टानि। ततः निपातानां द्योतकत्वं शाब्दिकमतरीत्या संसाध्य तार्किकमतम् उपन्यस्तम्। ते हि उपसर्गाणां द्योतकत्वं तदितर निपातानां च वाचकत्वम् इति कथयन्ति। साक्षात् प्रत्यक्षतुल्ययोरिति कोशात् इति प्रमाणमपि तत्र प्रदर्शयन्ति। ततः तैः स्वमतपोषणाय सकर्मकत्व कर्मत्वलक्षणे च
परिष्कृते। परन्तु उपसर्गाणां द्योतकत्वं तदितर निपातानां वाचकत्वम् इत्यत्र वैषम्ये बीजाभावात् तन्न संभवति इति सयुक्ति प्रतिपादितम् अस्माभिः। एवमेव स्वसमभिव्याहृत निपातान्यतरार्थ फलशालित्वं कर्म इति स्वीकारेपि साक्षात् क्रियते गुरुः इत्यत्र साक्षात्कार रूप फलस्य निपातार्थ फलाश्रयत्वेपि धात्वर्थान्वयं विना कर्मत्वासंभव रूप दोषः भवत्येव इत्यनया रीत्या तार्किकमतं पूर्णतया निराकृतं। ततः प्रसंगात् निपातानां वाचकत्व निराकरणाय भूषणकारस्य या युक्तिरासीत् तत्रापि दोषस्य सत्वात् भूषणकारमतम् अनुद्य ग्रंथकारेण निराकृतं। तदुत्तरं निपातानां द्योतकत्वादर्थवत्वाभावेन तेषां प्रातिपदिकत्वं न स्यात्। प्रातिपदिकत्वाभावे तत्र पदत्वं न भवति इति कृत्वा तिङ् अतिङ् इति निघातस्वर वा भवति वा गच्छति इत्यादिषु न भवति इति इमां शङ्काम् उत्थाप्य द्योत्यार्थमादायैव निपातानाम् अर्थवत्वम् इति प्रतिपादितम्। इत्यनया रीत्या अयं पाठः समाप्तः। शुभमस्तु।